బాంధవులకు శుభోదయం ఈరోజు నుండి మనము శ్రీమద్ రామాయణం శ్లోకము రూపంలో వినబడుచున్నాం ఈ శ్లోకములు ఏ ఇంటిలో అయితే వినబడతాయో ఆ ఇంటికి ఆపదలు ఆటంకాలు రాకుండా ఆ శ్రీరామచంద్ర ప్రభు రక్షిస్తాడు అని నమ్ముదాం అలానే ఈ శ్లోకములు మీ ఇంట రోజు రావాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ధన్యవాదములు शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये अथ द्वितीयः सर्गः नारदस्य तु तद्वाक्यम् श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिम् यथावत्पूजितस्तेन देवर्षिर्नारदस्तथा आपृच्छ्यैवाभ्यनुज्ञातः स जगाम विहायसम् समुहूर्तम् गते तस्मिन् देव लोकम् मुनिस्तदा जगाम तमसा तीरम् जाह्नम् यास्त्वमिदूरतः स तु तीरम् समासाद्य तमसायामुनिस्तदा शिष्यमाह स्थितम् पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदम् तीर्थम् भरद्वाज रमणीयम् प्रसन्नाम्बु सन्मनुष्यमनो यथा न्यस्यताम् कलशस्तात् वल्कलम् मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम् ఏ భరద్వాజో వాల్మీకే నాత్మనా ప్రాయ్ మునేస్త వల్కల నియతో గురో స శిష్యహస్తయ వల్కల నియతేంద్రియ విచచారశ్యం సత్వతో విలం వనం త్యాసే మిథుల చరంతమ భగవాంస్త్రౌంచోశారుుణిస్వరం తస్మాత్తు మిథునాదేకం పుమాన్ సయ జఘా నవైర నిలయో నిషాదస్త పశ్యంశోత పరీతాంగీత भार्या तु निहतम् दृष्ट्वा रुराव करुणाङ्गिरम् वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै तथाविधम् द्विजम् दृष्ट्वा निषादेन निपातितम् ऋषेर्धर्मात्मनस्तस्य कारुण्यम् समपद्यत ततः करुणवेदित्वा दधर्मोऽयमिति द्विजः निशाम्यरुदतीम् क्रौञ्चीमिदम् वचनमब्रवीत् मा निषाद प्रतिष्ठान्तमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकमवधीः काममोहितम् तस्येत्थम् ब्रुवतश्चिन्ता बभूवदिवीक्षतः शोकार्तेनास्य शकुलेः किमिदम् व्याहृतम् मया चिन्तयन् समः प्राज्ञश्चकारमदिमान् मतिम् शिष्यम् चैवाब्रवीद्वाक्यमिदम् सहरिपुङ्गवः पादबद्धोऽक्षरसमस्तन्त्रीरय समन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमम् प्रतिजग्राह सन्तुष्टस्तस्य तुष्टो भवन्मुनिः कृत्वा तीर्थे तस्थि तमेव चिंत मुपावर्तत वै मु भरद्वाजस्तः शिष्यो विनीत श्रुतवान् गुरो कलश पूर्णमादाय तो नुजगा स प्रवश्याश्रम पदम शिष्येण सह धर्म उपथाचान्याध्यान स्थितम त्रह्म तो लोककर्ता स्वयं प्रभु चुर्मुखो महातेजा द्रष्टुमंग दृष्ट्वा सहसोत्था व्य प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः पूजयामास तम् देवम् पाद्याघ्यासनवन्दनैः प्रणम्यभिधिवच्चैनम् पृष्ट्वा चैव निरामयम् अथोपविश्य भगवानासने परमार्चिते వాల్మీకే చందిదే శాసనం తద బ్రహ్మణామను జ్ఞాత సోప్యుపాశదాసే ఉపవిష్ట తస్ సాక్షాల్లోకపితమహే తద్గతేనై మనసా వాల్మీకిర్ధ్యానమా స్థిత పాపాత్మనా కష్టం వైరగ్రహణ బుద్ధినాదశం చారురవం క్రౌంచదకారణా शोचन्नेव पुनः क्रोञ्चीमुपश्लोकमिमम् जगौ पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन्मुनिपुङ्गवम् श्लोक एवास्वयम् बद्धो नात्र कार्या विचारणा मच्छन्दा देवते ब्रह्मन् प्रवृत्तेयम् सरस्वती रामस्य चरितम् कृत्स्वम् कुरुत्व ऋषिसत्तमा धर्मात्मनो भगवतो लोके रामस्य धीमतः वृत्तम् कथय धीरस्य यथा ते रहस्यम् च प्रकाशम् च यद्वृत्तम् तस्य धीमतः रामस्य सहसौमित्रे राक्षसानाम् च सर्वशः वैदेह्याश्चैव यद्वृत्तम् प्रकाशम् यदिवारहः तच्चाप्यविदितम् सर्वम् विदितम् ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथाम् पुण्याम् श्लोकबद्धाम् मनोरमाम् यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् लोकेषु प्रचरिष्यति यावद्रामस्य रामस्य च कथा त्वत्कृता प्रचरिष्यति तावदोध्वमधश्च त्वम् मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा ब्रह्म तत्रैवान्तरधीयत ततस्य शिष्यो भगवान् मुनिर्विस्मयमाययौ तस्य तास्था शिष्यास्ततः सर्वे जगुश्लोकमिमम् पुनः मुहर् मुहः प्रीयमाणाः प्राहुश्चभुष विस्मिताः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद्भूयः शोक श्लोकत्वमागतः तस्य बुद्धिर्यम् जाता महर्षेर्भावितात्मनः कृत्सम् रामायणम् काव्यमीदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैस्तदास्य रामस्य च कारकीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करम् काव्यमुदारदर्शनः तदुभगत सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दश वधम् निशामयध्वम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः